हरि ओम्। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात् अत्यतिष्ठद्दशाङ्गुलम्। पुरुषमेवेदकं सर्वं यद्भूतं यच्च भव्यम् इतामृतत्वशेषानः यदन्नेनातिरोहति। एतावानस्य महिमा ततोऽध्यायादिश्च पूरुषः। पादोऽस्य विश्वाद्भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैः पुरुषः। पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनाशनने अभि तस्माद्विराजजायत। विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः। यत्पुरुषेण हविषाः देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मं शरत्हरिः। सप्तास्यासन्त हृदयः त्रिसप्तसमिदकृताः देवायज्ञसन्तन्मानाम् अबद्धन् पुरुषं पशुं तञ्यज्ञं बहिर्षि प्रौक्षण्ये पुरुषं जातमग्नतः। तेन देवा अजयन्तां साध्याऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः ऋचः सामानि जग्निरे छन्दां पुंसि जग्निरे तस्मात् यतस्तस्मात् अजायतां तस्माद्दश्वा अजायन्तां ये केचोपदयातः गावो हजग्निरे तस्मात् तस्माज्जाता अजावयः। ॐ यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्य को बाहु का ऊरुपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः पदभ्यां शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रार्धि अग्निश्च प्राणाद्वायुरजायत। नाभ्यामसिदन्तरिक्षं च शीर्ष्णोऽध्यो समवर्तत पदभ्यां भूमिर्दृशश्रोत्रात् तथा लोकाकुम्मकल्पयन्। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते। धाता पुरस्ताद्यमुदा जहार सक्रप्रविद्वान् प्रतिशश्चतुस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते। ॐ यज्ञेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन् ते हनाकं महिमाना सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। हरिः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह। ॐ तां आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। ॐ अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीमा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीम् ईं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोस्तबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। ॐ उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि। राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। ॐ क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीक्षिणीम् ईश्वरीं कुं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचस्तत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रेश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। ओमापसृजन्तु स्निग्धानि चिकली तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले। ओमार्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह। ओमार्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह। ॐ तां आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासुष्वान विन्देयं पुरुषानहम्। ॐ यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशं च श्रीकामस्तततं जपेत्। ॐ पद्मानने पद्म ऊरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। ॐ अश्वदाये गोदाये।